अत्र अत्र इदानीं तत्तुल्यं वेदशब्देन इत्यत्र प्रकृतिकः अर्थः स्वीकृतः वर्तते इत्युक्ते वेदः इत्युक्ते वेदशब्दस्य अर्थः इत्यर्थः स्वीकृतः एवं खलु इतोपि तस्यैव अपरः अन्यथा अर्थं वदति तत्तुल्यं वेदशब्देन इति उक्तं खलु तस्य इतोपि एकः अन्यथा अर्थं वदति वेदशब्दस्य प्रकृते कः अर्थः इत्युक्ते वेदशब्दः श्रुतिपरः पूर्वत्र वेदशब्दस्य अर्थः इत्यर्थः उक्तः सम्यक् वा अत्र इदानीम् अन्यः इतोपि अन्यथा अर्थं वदति वेदशब्दः यः सः श्रुतिपरः इति अर्थं स्वीकरोति तर्हि यथा वेदशब्दाः नियमपूर्वम् इदानीं यदा वयं वेदाध्ययनं कुर्मः खलु तदा वेदाध्ययनं कथं क्रियते इत्युक्ते उच्चारण अनुच्चारणपूर्वकः एव पूर्वकमेव वेदाध्ययनं कर्तव्यम् इति वर्तते गुरु यद् उच्चारयति तत् पुनः शिष्यः तस्य अनुकरणं करोति तर्हि उच्चारण अनुच्चारणपूर्वकं वेदाध्ययनं कर्तव्यम् इति उच्यते तथा यदि वेदाध्ययनं क्रियते चेदेव तेन धर्मोत्पत्तिः भविष्यति अन्यथा तु नास्ति सम्यक् वा वेदाध्ययनं यदस्ति तत् उच्चारण अनुच्चारणपूर्वकं यदि क्रियते तर्हि केवलं तेन फलप्राप्तिः भविष्यति न अन्यथा अहं स्वयमेव वेदमन्त्राणाम् अध्ययनं करोमि इत्युक्ते तेन मह्यं फलं किमपि न प्राप्यते यदि ते एव मन्त्राः मया गुरोः निकटे गत्वा तैः यद् उच्चार्यते तस्य पुनः प्रत्युच्चारणं कृत्वा यदि मया अध्ययनं क्रियते तर्हि केवलं तेन मया यत् फलं प्राप्तव्यं तत् प्राप्यते सम्यक् वा तद्वदेव अत्रापि शब्दानां शास्त्रपूर्वकं यदि प्रयोगः क्रियते तर्हि केवलम् अभ्युदय प्राप्तिः नान्यथा इत्यर्थः तदेव वदति अपर आह तत्तुल्यं वेदशब्देन इति यथा वेदशब्दाः नियमपूर्वकाः इत्युक्ते उच्चारणपूर्वकाः इत्यर्थः नियमपूर्वमधीताः फलवन्तः भवन्ति एवं यः शास्त्रपूर्वकं शब्दान् प्रयुङ्क्ते सः अभ्युदयेन युज्यते इति अस्मिन् पक्षे वेदशब्दाः इत्यत्र कर्मधारय समासः स्वीक्रियते वेदश्चासौ शब्दश्च वेदशब्दः इति अर्थात् अत्र वेदशब्दः यः सः श्रुतिपरः एतावत् अवगतं वा आं महोदय स्पष्टं खलु इदानीं पश्यन्तु तर्हि मुक्तं ज्ञानपूर्वकशब्दानां प्रयोगः क्रियते चेत् तेन अभ्युदयप्राप्तिर्भविष्यति इति खलु पूर्वं पक्षद्वयं दर्शितमासीत् किं किं ज्ञाने धर्मः उत प्रयोगे ज्ञाने धर्मः इति उच्यते चेत् अधर्मोऽपि प्राप्नोति इति दोषश्च दर्शितः आसीत् इदानीं पुनः तदेव पक्षं स्वीकुर्मः तत्र दोषः नास्ति इति ज्ञाने एव धर्मः इति पुनः आरभ्यते अथवा पुनरस्तु ज्ञाने एव धर्मः प्रथमः पक्षः चिन्तितः आसीत् खलु तत्र दोषः अपि दर्शितः दोषः अस्ति इति कृत्वा सः पक्षः न स्वीकर्तव्यः अपि तु किं कर्तव्यं ज्ञानपूर्वकशब्दप्रयोगे धर्मः इति पक्षः स्वीकर्तव्यः इति निरूपितम् इदानीं पुनः सिद्धान्तिनः समाधानं वदन्ति यत् ज्ञाने एव धर्मः ज्ञानेनापि धर्मः भवितुमर्हति इति पूर्वमेव दर्शितः खलु तत्र दोषः यदि ज्ञाने धर्मः चेत् तथा धर्मः इति तदेव इदानीं पुनः दर्शयति ननु च उक्तं ज्ञाने धर्मः इति चेत् तथा धर्मः इति दोषः पूर्वं दर्शितः खलु इति चेत् न अयं दोषः न किमर्थम् इत्युक्ते वयं वैयाकरणाः शब्दप्रमाणकाः वयम् इति वदामः अस्माभिः शब्देन यदुच्यते तदेव अङ्गीक्रियते शब्दः एव अस्माकं प्रमाणं परमं प्रमाणं शब्दः एव तर्हि शब्दः यद्वदति तदेव वयं प्रमाणत्वेन अङ्गीकुर्मः तर्हि शब्देन तु किम् उच्यते शब्दः ज्ञाने धर्मं वदति शब्दज्ञाने अधर्मः इति शब्देन कुत्रापि न उक्तम् अतो अस्माभिः कल्प्यते केवलं सम्यक् वा शब्दः किं वदति शब्दज्ञाने सति धर्मः भवति धर्मोत्पत्तिर्भवति इति केवलं वदति अपशब्दज्ञाने सति अधर्मोत्पत्तिः इति शब्देन न उच्यते
तर्हि वयं शब्दप्रमाणकाः इति कृत्वा शब्दः यद् वदति तदेव अस्माकं प्रमाणम्। तर्हि शब्देन तु शब्दज्ञाने धर्मः इति उच्यते इति कृत्वा तदेव अस्माभिः प्रमाणत्वेन स्वीक्रियते। वा अपशब्दज्ञाने सति अधर्मः इति शब्देन कुत्रापि न निरूपितम् इति कृत्वा किं न भवति, अपशब्दज्ञाने सति अधर्मोत्पत्तिर्भवति इति यदुक्तं तद् वक्तुं न शक्यते खलु। अवगतं वा? किञ्चित् भ्रमामि पुनः। इदानीं किम् उच्यमानम् इति अवगतं वा? अर्थात् प्रथमः पक्षः पूर्वं निरूपितः स्मर्यते वा तत्? आम्। तत्र एकः दोषः अपि दर्शितः। कः दोषः? शब्दानां ज्ञाने धर्मः इति उच्यते चेत् यथा शब्दानां ज्ञानं तद्वदेव अपशब्दानामपि ज्ञानं भवति इति कृत्वा अधर्मोत्पत्तिरपि स्यात् इति दर्शितम्। अस्तु, आम् सत्यम्। इदानीं किं वदन्ति इत्युक्ते सः दोषः न, भवद्भिः यः दोषः तत्र दर्शितः सः दोषः अत्र न भवति। किमर्थम् इत्युक्ते वयं वैयाकरणाः शब्दप्रमाणकाः, शब्दः यद्वदति तदेव अस्माकं प्रमाणम्। सम्यक् वा? तर्हि शब्देन किम् उच्यते? शब्दज्ञाने धर्मः इति शब्देन उच्यते। शब्दस्य यदि ज्ञानमस्ति तर्हि तेन धर्मोत्पत्तिर्भवति इति शब्दः वदति। सम्यक् वा? अपशब्दज्ञाने अधर्मः इति तु शब्देन न उच्यते। तर्हि शब्देन यत् उच्यते तदेव अस्माभिः प्रमाणत्वेन स्वीक्रियते। सम्यक् वा? अपशब्दज्ञाने अस्ति अधर्मः इति तु शब्देन न उच्यते इति कृत्वा अत्र किं न भवति, अधर्मोत्पत्तिर्न भवति इत्यर्थः। इदानीम् अत्र इतोपि एकम् अस्ति यत् अशिष्टैः यद् अशिष्टं पुनश्च अप्रतिषिद्धं यस्य प्रतिषेधः अपि न उक्तः, यच्च अशिष्टैः न प्रयुक्तं तादृशाः ये शब्दाः सन्ति तैः धर्मोत्पत्तिरपि नास्ति अधर्मोत्पत्तिरपि नास्ति। यथा इदानीं हिक्कित, हस्तित, अन्वित इत्यादयः शब्दाः केचन प्रयुज्यन्ते, एतेषां प्रतिषेधोऽपि कुत्रापि न उक्तः अस्ति, पुनश्च एते न प्रयोक्तव्याः इत्युक्ते शिष्टैः अपि एते शब्दाः न प्रयुक्ताः। सम्यक् वा? तर्हि एतादृशाः ये शब्दाः सन्ति तैः शब्दैः धर्मोत्पत्तिरपि नास्ति अधर्मोऽपि नास्ति, किमपि न भवति तेन इति। धर्मः अपि न अधर्मः अपि न। सम्यक् वा? तदेव अत्र लिखितमस्ति। एकवारं पङ्क्तिं पठामि, यदि समन्वयः न भवति चेत् प्रष्टुं शक्यते। नैष दोषः शब्दप्रमाणकाः वयं यत् शब्द आह तदस्माकं प्रमाणं। शब्दश्च शब्दज्ञाने धर्ममाह न अपशब्दज्ञाने अधर्मम्। यच्च पुनः अशिष्ट अप्रतिषिद्धं नैव दोषाय भवति न अभ्युदयाय। तद्यथा हिक्कित हसित कण्डुइतानि नैव दोषाय भवन्ति नाभ्युदयाय। सम्यक् वा? समन्वयः जातः वा अत्र? आं महोदय। खलु इति एकं समाधानं। तर्हि ज्ञाने धर्मः इति उच्यते चेत् दोषः नास्ति इति उक्तम्। इतोपि एकं समाधानमपि वदन्ति। किम् इत्युक्ते अपशब्दाः ये सन्ति खलु ते शब्दज्ञानं प्रति सहकारिणः भवन्ति। अपशब्दानां सहकारेणैव शब्दस्य ज्ञानं भवति इति कृत्वा शब्दज्ञाने सति यत् फलं तदेव अपशब्दज्ञानस्यापि इति निरूपणं क्रियते इतः परम्। यदि गावी, गोणी, गोता, गोतलिका इत्यादयः अपभ्रंशाः इति यदि मया ज्ञायते तर्हि खलु गौः इति शब्दः साधु इति अहं ज्ञातुं शक्नोमि। एवं यदि मया साधुशब्दानां ज्ञानं मह्यं भवेत् इत्युक्ते मह्यम् अपशब्दाः के इत्यपि ज्ञानं भवेदेव। सत्यं। यदि एते अपशब्दाः इत्यदि मह्यं ज्ञानम् अस्ति तर्हि खलु गौः इति साधुशब्दः इति अहं ज्ञातुं शक्नोमि।
अपशब्दानां सहकारेण शब्दस्य ज्ञानं जायते इदानीं सत्यम् एवं खलु आम् स्पष्ट सत्यम् यः अपशब्दान् जानाति सः एव शब्दान् ज्ञातुं शक्नोति तर्हि सत्यं महोदय ज्ञाने ज्ञाने कर्मः इति तस्य कः अभिप्रायः इत्युक्ते अपशब्दज्ञानपूर्वकशब्दज्ञाने किम् अपशब्दज्ञानपूर्वकं यत् शब्दज्ञानम् अस्ति तर्हि केवलं धर्मोत्पत्तिर्भवति नान्यथा अर्थात् अपशब्दमपि यः जानाति शब्दमपि यः जानाति सः अपशब्दानां प्रयोगं करोति यतः सः जानाति अयम् अपशब्दः इति तर्हि सः किं करोति शब्दानामेव प्रयोगं करोति तर्हि अपशब्दज्ञानपूर्वकं शब्दज्ञानमस्ति एव धर्मोत्पत्तिर्भवति इत्यर्थः अथवा अभ्युपायः एव अपशब्दज्ञानं शब्दज्ञाने अर्थात् शब्दज्ञानं प्रति अपशब्दज्ञानं सहकारी भवति यो हि अपशब्दान् जानाति शब्दानपि सौ जानाति यस्मै अपशब्दस्य ज्ञानमस्ति सः एव तस्मै शब्दज्ञानमपि भविष्यति यस्मै शब्दज्ञानं तस्मै एव क्षम्यतां यस्मै अपशब्दज्ञानं तस्मै शब्दज्ञानमपि भवत्येव तदेव ज्ञाने धर्मः इति दोषः अर्थादापन्नं भवति अर्थात् ज्ञाने धर्मः यः वदन् अस्ति तस्य कः आशयः अन्तर्गत्वा इति चेत् अपशब्दज्ञानपूर्वके शब्दज्ञाने धर्मः इति तस्य तत्र विवक्षा वर्तते इत्यर्थः अपशब्दज्ञानान्तरीयकत्वात् शब्दज्ञानस्य पृथक्फलम् अपशब्दज्ञानस्य नास्ति यदि शब्दस्य ज्ञानं भवेत् चेत् अपशब्दस्य ज्ञानं भवेदेव इति कृत्वा पुनः अपशब्दज्ञानस्य किमपि पृथक् फलं नास्ति ज्ञाने सति यत् फलं तदेव अपशब्दज्ञानस्यामि इत्यर्थः स्पष्टं वा एतावत् किञ्चित् ध्वनिः भवत्याः ध्वनिः स्पष्टता नास्ति महोदय सत्यं सत्यं अंजलि भगिनी भवती म्यूट् मध्ये तिष्ठति चेत् सम्यक् भवति इति मम मतिः अहं म्यूट् करोमि चेत् कथं पाठयामि ओहो क्षम्यतां परन्तु तत्र अहम् आदौ अन्यत् नाम आसीत् किल अस्तु क्षम्यताम् प्रायः अत्र पाठेन सह अन्यापि ध्वनिः श्रूयमाणा स्यात् यथा अत्र किञ्चित् अद्य छात्राः कोलाहलं कुर्वन्तः सन्ति तस्मात् कारणात् न महोदये तत्र सङ्केतदोषः भाति तदपि स्यात् तत्रापि समस्या स्यात् इदानीं श्रूयमाणं वा इदानीं सम्यक् अस्ति श्रूयते खलु अस्तु समाधानान्तरं निरूपयामि इदानीं किं वदन्ति इत्युक्ते समाधानान्तरं यदुच्यमानं तत्र अपशब्दज्ञानमस्ति खलु तद् शब्दज्ञानं प्रति कारणं भवति इति अस्तु वा कथं इत्युक्ते यदि मया गौः इति शब्दः यदि गाव्यादयः मह्यम् अस्ति तर्हि गौः इति शब्दः साधुः इति अहं ज्ञातुं शक्नोमि महोदय आं महोदय परन्तु महोदय तर्हि अपशब्दान् अपि ये जानन्ति शब्दान् अपि जानन्ति तर्हि एव धर्मप्राप्तिर्भवति तस्य यदि केचन अपशब्दज्ञानम् अधिकं भवति परन्तु साधुशब्दज्ञानम् अल्पमेव भवति तर्हि अपि धर्मप्राप्तिर्भवति वा सत्यम् इत्युक्ते तत्र कथं
न महोदय, ध्वनिः सम्यक् नास्ति। गौः इति एकः शब्दः आदौ न श्रूयते इदानीमपि। आम् आम्। अत्र अद्य नेट्वर्क् समस्या अस्ति किञ्चित्। भवती यदा पाठयति तदा छिन्नः जातः, नो चेत् यदा वार्तालापं करोति सम्यक् एव आयाति। इदानीं श्रूयमाणं खलु? महोदय इदानीम् अहं वदामि एकवारं। भवत्या इदानीं प्रश्नः खलु, अपशब्दज्ञाने सति अधर्मः अधिकः भवत्या इदानीं प्रश्नम्। स्पष्टं न श्रूयते महोदय। सत्यं न श्रूयते एव इदानीम् इतोपि अद्य आदौतः एवमेव आसीत् ध्वनिः, परन्तु श्रूयते वा? किञ्चित् इदानीं श्रूयते महोदय। इदानीम् अहं स्थानं परिवर्तितं पश्यामः। अवगम्यते यत् सामान्येन अधर्मशब्दाः एव अधिकाः, अपशब्दाः एव। अपशब्दाः, क्षम्यताम्, अपशब्दाः एव अधिकाः, साधुशब्दाः तु अल्पाः एव। एवं चेदपि धर्मप्राप्तिर्भवेत्। किमर्थं तथा उच्यते इत्युक्ते पश्यन्तु, इदानीं यः गौः इति साधुशब्देन यः धर्मः उत्पद्यते खलु, आम्, तेन ये गाव्यादयः अपशब्दाः सन्ति तेन यः अधर्मः उत्पन्नः खलु सः नश्यति। श्रुतं वा? श्रूयमाणं वा इदानीं? स्पष्टं खलु? यः गाव्यादिशब्देन यः अधर्मः उत्पद्यते सः अधर्मः गौः इति साधुशब्देन यद् धर्मोत्पत्तिर्जाता खलु या, तया धर्मोत्पत्त्या तस्य नाशः भविष्यति, अर्थात् तेन धर्मेण अधर्मस्य नाशः भविष्यति। अस्तु वा? तदेव इदानीं तत्र दृष्टान्तत्वेन अग्रे दर्शयन्ति। किमिति यथा इदानीं पश्यन्तु, एकः कूपः निर्मातव्यः अस्ति। तर्हि कूपस्य खानकः यः भवति, अर्थात् कूपस्य खननं यः करोति, सः कूपखननकरणवेलायां तत्र यद् किं पांशु इत्यादिकं सर्वमपि तत्र यद् उत्पद्यते तेन लिप्तः भवति। एवं खलु? मालिन्ययुक्तः भवति सः। इदानीं श्रूयमाणं खलु? आम् श्रूयमाणं। तर्हि सः पुनः तेन कूपखानकः तत्र कूपखननवेलायां मृदादिना अवलिप्तः यः, सः तत्र खननं यदा समाप्यते तदा यत् जलमुत्पद्यते खलु, जलप्राप्तिः भवति खलु, तेन जलेन पुनः शुद्धः भविष्यति स्नानादिकं कृत्वा। सम्यक् वा? तद्वदेव अत्रापि अपशब्दानां प्रयोगे, अपशब्दानां ज्ञाने सति यः अधर्मः उत्पन्नः सः अधर्मः, शब्दज्ञाने सति यः धर्मः उत्पद्यते तेन नश्यति इत्यर्थः। अवगतं वा? इदानीम् अत्र तदेव उच्यते अग्रिमम्। अहं पठामि पङ्क्तिं, यदि समन्वयः न भवति चेत् प्रष्टुं शक्यते, पुनः समन्वयं कुर्मः। अथवा कूपखानकवदेतद् भविष्यति, तद्यथा कूपखानकः कूपं खनन् यद्यपि मृदा पांशुभिश्च अवकीर्णो भवति, अवकीर्णे इत्युक्ते लिप्तः भवति इत्यर्थः, सः अप्सु सञ्जातासु ततः एव तं गुणमासादयति, येन स च दोषो निर्हण्यते, भूयसा च अभ्युदयेन योगो भवति। अर्थात् सः पांशुभिः यः अवकीर्णः आसीत्, सः तेनैव जलेन, तत्र यदुत्पन्नं जलं तेनैव जलेन तद्गुणं किं करोति? निवारयति। तद्वदेव एवमिहापि यद्यपशब्दज्ञाने अधर्मः, तथापि यः तु असौ शब्दज्ञाने धर्मः तेन स च दोषः निर्घानिष्यते। हनहिंसागत्योः इति धातोः रूपं तत्र, अर्थात् धर्मेण अधर्मस्य नाशः भविष्यति इत्यर्थः। भूयसा च अभ्युदयेन योगो भवति, अतः तस्य अभ्युदयेन योगः भविष्यति इत्यर्थः। एतावत् स्पष्टं वा?
स्पष्टं महोदय। स्पष्टं खलु? अत्र दृष्टान्तः दर्शितः। प्रतिपकारः तदेव वदति तत्र किमर्थम् इत्युक्ते पश्यन्तु धर्मप्राप्तिः यदस्ति खलु धर्मप्राप्तिरूपं यत् फलं तद् उत्कृष्टं फलम् अधर्मप्राप्तिरूपं यत् फलं तत् किञ्चित् निष्कृष्टं फलं तर्हि उत्कृष्टेन फलेन यद् अल्पं अधर्मेण यद् अल्पं प्राप्तं फलं तद् किं भवति तस्य नाशः भविष्यति तदेव प्रतिपकारः वदति उत्कृष्टधर्मफलावाप्तौ स्वल्पम् अधर्मफलमुत्पन्नमपि अनुत्पन्नकल्पं भवति इत्यर्थः स्पष्टं वा स्पष्टं महोदय खलु तर्हि किं जातम् इदानीम् इत्युक्ते ज्ञाने सत्यपि धर्मोत्पत्तिर्भवति न केवलं ज्ञानपूर्वकशब्दप्रयोगे एव ज्ञाने सत्यपि धर्मोत्पत्तिः वर्तते तत्र यः दोषः पूर्वं दर्शितः आसीत् सः दोषस्तु इदानीं वारितः एतावत् स्पष्टं खलु एतावत् भवतु अद्य समयः जातः अस्ति इतः परं अग्रिमं श्वः अनुवर्तयामः अनेके धन्यवादाः प्रायः सर्वेभ्यः अवगतम् इति भावयामः अधुना इदानीं समापयामः योगेन चित्तस्य पदेन वाचां फलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रपरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि तत्कर्म यन्न बन्धाय साविद्याया विमुक्तये आयासाय परं कर्म विद्यान्याशिल्पनैपुणम्